एहसास कश्मीर। मृदपि च चन्दनमस्मिन् देशे ग्रामो ग्रामः सिद्धवनम् यत्र च बाला देवी स्वरूपा बाला सर्वे श्रीरामाः। अयि राष्ट्रभाव भरिताः भाषा प्रेमिणः भारत भू सेवकाः वार्तावली कार्यक्रमस्य नूतने अंके अहं गवीषद् द्विवेदी अभिवादये सर्वान्। अहं ऋचा अपि सर्वान् दर्शकान् प्रति प्रणतिं विनिवेदयामि। स्वागतानन्तरं यथाक्रमम् आद्ये प्रभागे तु अवसरः भवति ज्ञानाभिवर्धनाय। ज्ञानं च निहितमस्ति ऋषिमुनीनां कृतिषु। ततः एव प्रत्यङ्कं नूतनं सुभाषितं लयबद्धं कृत्वा हिन्द्याङ्ग्लानुवादाभ्यां सह उपस्थापयामः। दर्शकाः किं बोधयति अद्यतनं सुभाषितम् इति अवलोकयन्तु। रक्षणं चैव व्यवहारस्य चार्जवम्। प्रजा को प्रसन्न रखना, सत्य की रक्षा करना और व्यवहार में सरलता रखना राजाओं का सनातन धर्म है। Keeping the people happy, protecting the truth, and keeping simplicity in behavior is the eternal religion of the kings. साधु राज्यः धर्मं ज्ञात्वा अनन्तरं क्रमः अस्ति देश-विदेश घटना ज्ञानस्य। दर्शकाः तर्हि प्रस्तूयन्ते प्रवाहि वार्ताः। भवन्तः जानन्ति एव अत्र गतसप्ताहे घटितासु प्रमुखासु घटनासु काश्चन घटनाः संकलय्य प्रदर्श्यन्ते। प्रधानमंत्री नरेंद्र मोदी दृश्य श्रव्य तंत्र प्रणालिकया दादर नगर हवेली दमनदीवयोः क्षेत्रीय पंचायती राज परिषदः उद्घाटन सत्रं संबोधितवान्। एकस्मिन् अन्ये कार्यक्रमे प्रधानमंत्री मध्यप्रदेशे सत्पुरुष शिरोमणेः गुरुदेवस्य श्री रविदासवर्यस्य स्मारकस्थले भूमिपूजनम् अथ स्मारकस्य शिलान्यासमपि कृतवान्। अगस्त मासस्य 16 दिनाङ्के कृतज्ञदेशेन पूर्व प्रधानमन्त्रिणः भारत रत्नालंकृतस्य अटल बिहारी वाजपेयी वर्यस्य पंचमी पुण्यतिथिः आचरिता। कविहृदयस्य अटल बिहारी वाजपेयी वर्यस्य स्मरणे राष्ट्रपतिः, उपराष्ट्रपतिः, प्रधानमन्त्री अथ अनेके वरिष्ठाः नेतारः सदैव अटल इति स्मृतिस्थले अटल बिहारी वाजपेयी वर्याय श्रद्धाञ्जलिम् अर्पितवन्तः। राष्ट्रपति पदासीना द्रौपदी मुर्मुः कोलकातायाः राजभवने ब्रह्मकुमारिभिः सञ्चालितस्य व्यसनमुक्त भारताभियानस्य अन्तर्गतम् आयोक्ष्यमाणस्य मम बंगालं व्यसनमुक्तं बंगालम् इत्यस्य अभियानस्य शुभारम्भम् अकरोत्। राष्ट्रपतिवर्या भारतीय नौसेनायाः विन्ध्यगिरि इत्येतस्य पोतस्य शुभारम्भ समारोहे अपि सम्मिलिता अभवत्। भारतीयान्तरिक्षानुसन्धान संघटनेन भारतस्य महत्वाकांक्षिणः तृतीय चन्द्रयानस्य यात्रान्तर्गतं चन्द्रे परिभ्रमणाय लक्ष्यीकृतं प्रज्ञानं वहतः अन्तरिक्षयानस्य विक्रम नाम्नः तदीयावतारक यन्त्रात् सफलतया पृथक् अभवत्। केन्द्रीय वित्तमन्त्री पदासीना निर्मला सीतारमण वर्या ओडिशायाः पुरीनगरे ब्लू फ्लैग समुद्रतटे मदीया मृत्तिः मदीयः देशः इत्येतं विषयमधिकृत्य सिक्ते सज्जितां सुन्दरकलाम् अवलोकितवती। एतां कलां प्रसिद्ध सिक्तकलाकारः सुदर्शन पटनायकः निर्मितवान् अस्ति। G20 चलच्चित्र महोत्सवः सत्यजीत रे इत्येतस्य पाथेर पांचाली इत्याख्येन चलच्चित्र प्रदर्शनेन समं समारब्धः। चलच्चित्र महोत्सवस्य उद्देश्यं भारतीय चलच्चित्र क्षेत्रे G20 देशानाम् आमन्त्रित देशानां मध्ये प्रवर्तमान जीवत् सहयोगात्मक सहभागितायाः सुदृढीकरणम् अस्ति।
गुजरातस्य गान्धीनगरे विश्वस्वास्थ्य संघटनेन आयुष मन्त्रालयेन च सम्मिल्य प्रथमं पारम्परिक चिकित्सा वैश्विक शिखर सम्मेलनं समाचरितम्। सम्मेलनस्य प्रमुखं लक्ष्यं समेषां स्वास्थ्य सुनिश्चयनम् अस्ति। जम्मू कश्मीरे श्री बूढ़ा अमरनाथ यात्रा आरब्धा। यात्रायाः प्राक् परम्परागत रीत्या भूमिपूजनं विहितम्। तीर्थयात्रिणां प्रथमः समूहः जम्मू संभागस्य भगवती नगराधार शिविरात् प्रस्थितम्। एषा यात्रा पुंछ जनपदस्य मण्डी पर्वतेषु अगस्त मासस्य 27 दिनाङ्कान् यावत् प्रचलिष्यति। भारतस्य मल्लयोद्ध्री अन्तिम पंघालः स्वर्णेन सह विश्वचषकं विजितवती। इयं जॉर्डन इत्यत्र आयोज्यमान 20 वर्षाधो वर्गीय विश्वमल्ल स्पर्धायां 53 किलोग्राम भारवर्गे स्वर्णपदकजये सफलतां प्राप्तवती। अन्तिमद्वन्द्वे पंघालः यूक्रेन दलस्य मल्लयोद्ध्रीं 4-0 अंकान्तरालेन पराजितवती। स्वातन्त्र्य दिनानुषङ्गेण विविधाः कार्यक्रमाः भारते आयोजिताः। एतस्मिन् अवसरे विविधाः प्रकल्पाः, विविधानि अभियानानि वा भारतस्य यशस्विना प्रधानमन्त्रिणा समारब्धानि। एतेषु एव अन्यतममस्ति मेरी माटी मेरा देश इत्यभियानम्। आयान्तु दर्शकाः, एतदाधारितम् एव विशेषं वृत्तं पश्यामः अत्र। मदीया भारत भूमिः अथ एतामेव परम पवित्रां भूमिमुद्दिश्य हुतात्मवतां परं प्रायः विस्मारितानां वीराणां वीराङ्गनानां च शौर्यं धैर्यं प्रति कृतज्ञतां प्रकटयितुम् अमृत महोत्सवान्तर्गतं मेरी माटी मेरा देश इत्येतत् राष्ट्रियम् अभियानम् आरब्धं प्रधानमन्त्रिणा। यस्मिन् विषये तेन स्वकीयस्य मासिकस्य मन की बात कार्यक्रमस्य 300तमे अंके अपि पूर्वमेव ज्ञापितम् आसीत्। अगस्त मासस्य 9 दिनाङ्कतः 30 दिनाङ्कं यावत् अखिल देशस्तरीयम् एतदभियानं देशस्य विस्मृतवतः एव हुतिङ्गतान् वीरान् स्मारयितुं प्रकल्पितमस्ति। एतदर्थं चरणद्वयं सुनिश्चितीकृतम्। यत्र प्रथमचरणस्य अवधौ अगस्त मासस्य 9 दिनाङ्कतः 15 दिनाङ्कं यावत् मुख्यनगरेभ्यः मृत्तिकानयनं, ततः अगस्त मासस्य 16 दिनाङ्कतः 30 दिनाङ्कं यावत् विविध ग्रामेभ्यः विस्मृत वीराणां स्मारणपरं मृत्तिकानयनं निर्धारितम् अस्ति। समग्रतः एतस्य अभियानस्य अन्तर्गतम् अनेके कार्यक्रमाः अपि आयोज्यमानाः सन्ति। विशेषतः तु देशस्य विभिन्नेभ्यः क्षेत्रेभ्यः ग्रामेभ्यः च 7,500 संख्याकेषु कलशेषु वीरस्मारिकायाः मृत्तिकायाः आनयनम् इत्येव एतस्य अभियानस्य वैशिष्ट्यम्। मृत्तिकाभिः आभिः एव दिल्ल्याम् अमृतवाटिकायाः अपि निर्माणम् उपकल्पयिष्यते। नूनम् अभियानेन एतेन स्वातन्त्र्याय सर्वस्वम् अर्पितवद्भ्यः वीरेभ्यः श्रद्धाञ्जलिसमर्पणेन सह जनसमूहस्य राष्ट्रस्तरे अधिकोन्मुखीकरणं देशम् उद्दिश्य च अधिकं प्रेरणाप्रदानमपि समुपकल्पितम् अस्ति। येन देशस्य युवानः आगामि वंशक्रमं यावत् स्वराष्ट्रस्य गौरवविषयं सादरं सस्नेहं सगर्वं च प्रापयेयुः। देशस्य सर्वविध प्रगत्यै अधिकाधिकं सर्वात्मना च संयुक्ताः भवेयुः इति। एवं मृदपि चन्दनमस्मिन् देशे इत्येवं भावः सर्वेषु भारतीयेषु एतेन अभियानेन सह पुनः पुनः सम्प्रविशेत् इत्येव अभियानस्य एतस्य सम्पूर्णं साफल्यमिति। वार्तावली वृत्तं डीडी न्यूज़। उत्तमं वृत्तम्। अधुना तु क्रमः आगतः त्रिज्या प्रभागस्य।
पश्यन्तु कः अस्ति अद्यतनः संवादातिथिः। वार्तावल्याः तृतीया प्रभागान्तर्गत संवादाय अद्य विराजते विविध भाषाविद उर्दू कविः संस्कृतानुरागी कैरियर लॉन्चर इत्येतस्य संस्थापकः च सत्यनारायणन् आर्वर्यः। आम्, आगच्छन्तु वीक्षकाः, पश्यामः तावत् अनतिचिरमेव दृश्याङ्कितं संवादम् एतम्। वार्तावल्यां तृतीया प्रभागे अद्य अस्माभिः सह संवादाय उपस्थितः अस्ति संस्कृत संभाषणानुरक्तः शिक्षाविद् च सत्यनारायणन् आर् महोदयः। महोदय, एतस्मिन् संवादक्रमे वार्तावल्यां भवतः स्वागतं करोमि। नमस्कारः। नमस्कारः। भवान् माम् आहूतवान् तदर्थं धन्यवादः। यथा भवान् जानाति, अहम् इदानीं तु केवलं संस्कृत विद्यार्थी अस्मि। किंचित् लोपः जातः, कृपया क्षम्यताम्। सर्वप्रथमं तावत् प्रष्टुमिच्छामि यत् संस्कृताध्ययने रुचिः कथम् उत्पन्ना, पुनश्च कुतः भवान् संस्कृतसम्भाषणं पठितवान्? बाल्यकालात् एव मम गृहे किंचित् आध्यात्मिकवातावरणम् आसीत्। दक्षिणभारतगृहेषु यथा भवान् जानाति, बालाः प्रातः सायं श्लोकान् पठन्ति। मम फेवरेट् एकः अस्ति शङ्कराचार्य आदिशङ्करः कृतम् एकः काव्यमस्ति कनकधारास्तोत्रम्। तन्मध्ये अस्ति अङ्गं हरे फुलकभूषणमाश्रयन्तीं भृङ्गाङ्गने विमुकुलावरणं तमालम् आङ्गीकृता अखिल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताय मुक्ता मुहुर्विदधति वदने मुरारे प्रेमद्रप्रा प्रणयितानि गतागतानि इति। श्लोकपठनसामर्थ्यं किञ्चित् अभवत्, परन्तु सम्भाषणसामर्थ्यं न। 2015 मध्ये अहं संस्कृतभारती गत्वा सम्भाषणशिबिरम् अटेण्ड् कृत्वा प्रारम्भं कृतवान्। सम्भाषणयात्रा संस्कृतमध्ये। गृहे इदानीम् अहं केवलं संस्कृते नैव सम्भाषणं करोमि, केवलं संस्कृतमध्ये एव अहं करोमि, परन्तु फीड्बैक् केवलं तमिळम् आङ्ग्लमध्ये आगच्छति। तत् हैण्डिकेप् अस्ति। पुनः संस्कृतभारती गत्वा किञ्चित् इम्प्रूव् करणीयम् इति मम ध्येयः। वयं किमपि कार्यं कुर्मः, तस्य किञ्चन विशिष्टं प्रयोजनं भवति। एतत् कथनमपि अस्ति यत् प्रयोजनम् अनुद्दिश्य मन्दोऽपि न प्रवर्तते। तर्हि वयं ज्ञातुम् इच्छामः, वस्तुतः भवतः किं प्रयोजनमस्ति संस्कृताध्ययनस्य? मैं थोड़ा भाषा अनुरागी हूँ। आई लव लैंग्वेजेस। उसमें मेरी मातृभाषा तमिल है, जो आप जानते हैं प्राचीनतम भाषा अस्ति, प्राचीनतमा भाषा अस्ति। तेलुगु मध्ये मम अर्ली एजुकेशन अभवत् हैदराबाद नगरे। उर्दू अपि अहं पठितवान् और उर्दू में मैंने 3 किताबें भी लिखी हैं, कविताएं। जैसे एक मैंने अपने कंपनी श्रावयतु। एक नई सुबह का आगाज शायद यहीं से हो, एक नई सुबह का आगाज शायद यहीं से हो, रुखसते लैल और रोशन जहां शायद यहीं से हो, दराज से खून जिगर जिस चमन को सींच रहे थे, उस चमन में आमदे बहार शायद यहीं से हो। ये मैंने करियर लॉन्चर के लिए लिखा था, एक इम्पोर्टेंट एनुअल डे के संदर्भ में। उसी तरह से मैं चाहता हूँ, एटलीस्ट ये चैलेंज करना चाहता हूँ खुद को, कि संस्कृत को मैं इस तरह पढ़ पाऊँ क्या, जहाँ पर मैं सोच सकूँ कि कुछ कविताएं लिख पाऊँ, कुछ अनुवाद कर पाऊँ। ये मेरी एक थोड़ी सी प्रयोजनमस्ति, लक्ष्यमस्ति, इच्छा अस्ति। कर्तुं शक्नोमि वा न शक्नोमि वा इति समयमेव वदिष्यति। यथा अहं जानामि, भवान् शिक्षणक्षेत्रेण सम्बद्धः अस्ति। विविधेषु प्रशिक्षणसंस्थानेषु भवान् प्रशिक्षणार्थमपि गच्छति। वस्तुतः
कुत्र कुत्र संस्कृतछात्रेभ्यः वृत्तेः अवसरान् भवान् पश्यति? यदि अहं भविष्ये पश्यामि चेत् अनेकेषु कार्येषु ऑक्युपेशन्स् मध्ये संस्कृतस्य एप्लिकेशन् इतोपि वृद्धा भविष्यति। अनुवादम्, अनुसन्धाने पत्रकारितायां रिसर्च मध्ये टेक्नोलॉजी, it is said that Sanskrit is closest to being suitable for algorithm writing for computer languages. So as the world progresses and as India goes from $3 trillion economy to $10 trillion economies, there will be still a lot of interest in India, about India and about Indian knowledge systems all over the world. And I won't be surprised if Sanskrit as a language will become an essential core subject in every graduate and postgraduate programs. Even if you now see IIM Bangalore, we have a professor called Professor Mahadevan. He is a very passionate Sanskrit scholar, and he brings that into the classroom. It could be strategy, it could be economics, but if you understand Sanskrit, you will pick something there. Aham yada Raghuvamsham pathami, Raghuvamsha kavye leadership qualities kim asti, beautifully enunciated asti. Shloka after shloka after shloka, it is defining. I'm trying to recall that particular shloka. Bhima kantair nrupagunaihi yad babuvo upajivina agrishasya abhigamyasya yadav ratre ivarjuna. It is talking about that quality of a king is one who invokes two things in a person. Like Arnava, like the sea, he is very attractive. You want to go to the leader so that you can learn from him. At the same time, like the sea, he also is a little scary. I could relate with it when I was reading this shloka in Raghuvamsham. And there are hundreds of such shlokas. You take any of these kavyas, even Gita. It is an ancient solution to every modern leadership problem. You don't have to look any place else. Duvida asti chet Samadhanam Bhagavad Gitayam specific chapter gacchatu samadhanam bhavishyati Gita madhye eva. Aham mama chhatran sadaiva vadami swadeshe pujyate raja vidwan sarvatra pujyate. Samskrita jnanah kutra application bhavati iti, it is still a jury out there. It will happen in every field. But if you are learned, if you are seen as somebody who's full of knowledge and wisdom, I think opportunities will come to you in many more ways than you can imagine. And I always believe that knowledge is not necessary only for vrittihi. Dhanarjita arthameva pathanam pathanam karaniyam iti na. You have to do it to broaden your horizons. यथा भवान् उक्तवान् भवान् विविधाः भाषाः जानाति, भवतः प्रवासः अपि विदेशेषु भवति एव। वस्तुतः कुत्र कुत्र भवान् संस्कृत भाषायाः प्रभावं दृष्टवान्? इन द लास्ट डेकेड मैं जहां भी जाता हूं, दो तीन चीजों का हमेशा एको मिलता है इन द कॉन्टेक्स्ट ऑफ इंडिया. वन इज संस्कृत, सेकंड इज योगा, थर्ड इज आयुर्वेदा. जहां भी आप जाएंगे, अगर किसी को इंडिया की ओर रुचि है, इंटरेस्ट है, तो ये तीनों तो शुरू में ही आ जाते हैं. एंड देन इट इज लेफ्ट टू वो कितने इंटरेस्टेड हैं, पासिंग इंटरेस्ट है या बहुत इंटरेस्टेड है. मेरे भी ऐसे दोस्त लोग हैं जो विदेशी हैं, हिंदुस्तानी मूल्य के नहीं हैं. वो लोग वाइट कॉकेजियंस, दे आर स्टडीइंग रिमोटली संस्कृत फ्रॉम सम गुरु इन मैसूर, सम गुरु इन ऋषिकेश, और यहाँ पर आते हैं वो
एक कपल है, वो यहाँ आते हैं, 3-3, 4-4 महीने रहते हैं, रिफ्रेशर कोर्स करते हैं, वापस चले जाते हैं। ऐसा बहुत कॉमनली होने लग रहा है। मुझे लगता है कि ये अभी शुरुआत है, बहुत बहुत अर्ली डेज है। स्टडी इन इंडिया प्रोग्राम के तहत और हमारे संस्कृत यूनिवर्सिटी शुरू हुए हैं। इसमें 20-30% फॉरेन स्टूडेंट्स हों तो मुझे कोई ताज्जुब नहीं होगा। अन्तिमं तावत् वार्तावली अस्माकं प्रसिद्धः संस्कृतकार्यक्रमः अस्ति। अस्माकं दर्शकेभ्यः भवदीयः कः सन्देशः अस्ति? मुझे हमेशा ही लगा है कि वार्तावली जो काम कर रहा है ये बहुत अद्भुत है। मेरा ये आशा है कि आपका संस्कृत चैनल 24 आवर्स का हो तो कितना अच्छा रहेगा। और मैं एक्चुअली ये भी सोच रहा था कि क्रिकेट कमेंट्री 6-7-8 भाषाओं में शुरू हो चुका है। इसको आप जैसे लोग शायद संस्कृत में भी शुरू करना चाहिए ताकि यूथ इसकी ओर आ सके। तो मेरा ये मैसेज होगा उनको कि मातृभाषा के साथ संस्कृत को भी पिक करें, इंग्लिश को भी पिक करें। एक ऑक्यूपेशनल इंश्योरेंस देता है, दूसरा डेप्थ ऑफ नॉलेज देता है एंड फ्यूचर के लिए बहुत ज़रूरी है। और रक्षाबंधन के दिन संस्कृत डे है, उस दिन जो भी हो सकता है करें और वार्तावली को भी जितना हो सके उसके प्रचार में, उसके प्रसार में योगदान दें। ये मेरा आपके जरिए, आप ही के बारे में मैं विनती करूंगा सब युवाओं के साथ। अस्तु महोदय, एतस्मै संवादाय भवान् समयं कल्पितवान्, तदर्थं वार्तावली गणपक्षतः दूरदर्शन समाचारपक्षतः च हार्दिकान् धन्यवादान् ज्ञापयामि। नमस्कारः। धन्यवादः। शोभनम्। एतादृशाः संवादाः निश्चयेन एव सर्वेभ्यः दर्शकेभ्यः लाभप्रदाः सेत्स्यन्ति। सत्यं, यतः संस्कृतं संस्कृतज्ञाः च सर्वेभ्यः शुभं लाभम् एव कामयन्ते। ऋचे अधुना अग्रे सरामः गीतमयम् अग्रिमं प्रभागं प्रति। आम्, दर्शकाः पश्यन्तु वेदिका प्रकाशनेन निर्मितम् अनुप्राणित चलचित्राधृतम् एतत् संस्कृतगीतम्। केशः शिरः कर्णौ च भालं नेत्रे गल्लौ च। केशः शिरः कर्णौ च भालं नेत्रे गल्लौ च। नासिका मुखं दन्तः ओष्ठौ जिह्वा चिबुकम् ग्रीवा स्कन्धौ। नासिका मुखं दन्तः ओष्ठौ जिह्वा चिबुकं ग्रीवा स्कन्धौ। जिह्वा चिबुकं ग्रीवा स्कन्धौ। जिह्वा चिबुकं ग्रीवा स्कन्धौ। वक्षस्थलं च उदरं नाभिः कटिः पृष्ठम् तथैव श्रोणी। वक्षस्थलं च उदरं नाभिः कटिः पृष्ठं तथैव श्रोणी। कटिः पृष्ठं तथैव श्रोणी। कटिः पृष्ठं तथैव श्रोणी।
शोभनम् अनुप्राणितं संस्कृतगीतमेतत्। ऋचे एतस्यामेव गीतशृङ्खलायाम् अधुना वयं प्रस्तुमः स्वतन्त्रतागीतम्। तच्च गीतं प्रस्तौति प्रिया आर् पायिवर्या। गीतमेतत् श्रुत्वा राष्ट्रभावनया आप्लावितानि स्युः सर्वेषां मनांसि। नूनम् अनेन गीतेन तु सर्वेषु हृदयेषु राष्ट्रहितस्य भावना स्यात् पुनः सञ्चारिता। वीक्षकाः, एतस्य अङ्कस्य अल्पकालिकः समयः अपि गतः। तर्हि अस्माभिः एतया एव गीतप्रस्तुत्या सह विरम्यते अधुना। आगामि सप्ताहे पुनरागमिष्यामः वयं नवमङ्कम् आदाय। तावत् भवतात् नः वह च मङ्गलम्। नमो नमः। शक्ति समृद्धं युक्ति समृद्धं शक्ति युक्ति